ॐ नमो भगवते वासुदेवाय दशमस्कन्धः अथै को नाशीतितमोऽध्यायः श्रीशुक उवाच ततः पर्वण्युपावृत्ते प्रचण्डः पांसुवर्षणः भीमो वायुरभूद्राजन् पूयगन्धस्तु सर्वसः ततो मेध्यमयं वर्षं बलवलेन विनिर्मितम् अभवत् यज्ञशालायां सोऽन्वदृश्यत शूलधृक् तं विलोक्य बृहत्कायं भिन्नाञ्जनचयोपमां तप्त दष्टोग्रभ्रुकुटिमुखं सस्मारमुसलं रामः परसैन्यविदारणं हलं च दैत्यदमनं ते तूर्णमुपतस्थतुः तमाकृष्य हलाग्रेण बलवलं गगनेचरं मुसलेनाहनत्क्रुद्धो मूर्ध्नि ब्रह्मद्रुहं बलः सोपदद्भुविनिर्भिन्न ललाटोऽसृक्समुत्सृजन् मुञ्चन्नार्तस्वरं शैलो यथा वज्रहतोरुणः संस्तुत्यमुनयो रामं प्रयुज्या वितथाशिषः अभ्यसिञ्चन्महाभागा वृत्रघनं विबुधा यथा वैजयन्तीं ददुर्मालां श्रीधामाम्लानपङ्कजां रामाय वासी दिव्ये दिव्यान्याभरणानि च अथ तैरभ्यनुज्ञातः कौशिकीमेत्यब्राह्मणैः स्नात्वा सरोवरमगात् यतः सरयुराश्रवत् अनुस्रोतेन सरयूं प्रयागमुपगम्य सः स्नात्वा सन्तर्प्य देवादीन् जगामपुलःश्रमां गोमतीं गण्डकीं स्नात्वा विपासां सोण आप्लुतः गयां गत्वा पितृनिष्ट्वा गङ्गासागरसङ्गमे उपस्पृश्य महेन्द्राद्रौ रामं दृष्ट्वाभिवाद्य च सप्तगोदावरीं वेणां पम्पां भीमरथीं ततः स्कन्दं दृष्ट्वा ययौ रामः श्रीशैलं गिरिशालयं द्रविडेषु महापुण्यं दृष्ट्वाद्रिं वेङ्कटं प्रभुः कामकोष्णीं पुरीं काञ्चीं कावेरीं च सरिद्वरां श्रीरङ्गाख्यं महापुण्यं यत्र सन्निहितो हरिः ऋषभाद्रिं हरेः क्षेत्रं दक्षिणां मथुरां तथा सामुद्रं सेतुमगमन् महापातकनाशनं तत्रायुतमदाधेनूर्ब्राह्मणेभ्यो हलायुधः कृतमालां ताम्रपरणीं मलयं च कुलाचलम् तत्रागस्त्यं समासीनं नमस्कृत्याभिवाद्य च योजितस्ते न चाशीर्भिरनुज्ञातो गतोर्णवां दक्षिणं तत्र कन्याख्यां दुर्गां देवीं ददर्शसः ततः फाल्गुनमासाद्य पञ्चाप्सरसमुत्तमां विष्णुः सन्निहितो यत्र स्नात्वा स्पर्शद्गवायुताम् ततो भिव्रज्य भगवान् केरलांस्तु त्रिगर्तकान् गोकर्णाख्यं शिवक्षेत्रं सान्निध्यं यत्र धूर्जटेः आर्यां द्वैपायनीं दृष्ट्वा शूर्पारकमगाद्बलः तापीं पयोस्णिं निर्विन्ध्याम् मुपस्पृश्याथ दण्डकं प्रविश्य रेवामगमत् यत्र माहिष्मतिपुरी मनुतीर्थमुपस्पृश्य प्रभासं पुनरागमत् श्रुत्वा द्विजैः कथ्यमानं कुरु पाण्डवसंयुगे सर्वराजन्यनिधनं भारं मेने हृतं भुवः सभीमधुर्योधनयोर्गदाभ्यां युध्यतोर्मृधे वारयिष्यन्विनशनं जगामयदुनन्दनः युधिष्ठिरस्तु तं दृष्ट्वा यमौ कृष्णार्जुनावपि अभिवाद्याभमस्तुष्णीं किं विवक्षुरिहागतः हा। गदापाणी उभौ दृष्ट्वा संरब्धौ विजयैषिणौ मण्डलानि विचित्राणि चरन्ताविदमब्रवीत् युवां तुल्यबलौ वीरौ हे राजन हे भृकोदर एकं प्राणाधिकं मन्ये उतैकं शिक्षयाधिकं तस्मादेकतरस्येह युवयोः समवीर्ययोः न लक्ष्यते जयोन्यो वा विरमत्वफलोरणः न तद्वाक्यं जगृहतुर्बद्धवैरौ नृपार्थवत् अनुस्मरन्ता वन्योन्यम् दुरुक्तं दुष्कृतानि च दिष्टं तदनुमन्वानो रामो द्वारवतीं ययौ उग्रसेनादिभिः प्रीतैर्ज्ञातिभिः समुपागतः तं पुनर्नैमि सम्प्राप्त मृषयो याजयन्मुदा क्रत्वङ्गं क्रतुभिः सर्वैर् निवृत्ताखिल विग्रह तेभ्यो विशुद्ध विज्ञानम भगवान्तरद विभु ये नैवात्म विश्वत्म विस्वगम विदु स्वत्न ज्ञाति बंधु ज्ञातिबंधुसुृदृत रेजे स्व्योत्नु सुवासाः सुष्ठ्वलङ्कृतः एदृग्विधान्यसङ्ख्यानि बलस्य बलशालिनः अनन्तस्याप्रमेयस्य मायामर्त्यस्य सन्ति हि योऽनुस्मरेत रामस्य कर्माण्यद्भुतकर्मणः सायं प्रातरनन्तस्य विष्णोः सदयितो भवेत् ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेवतीर्थयात्रानिरूपणं नामयिको नाशीतितमोऽध्यायः श्रीकृष्णार्पणमस्तु